सुताय गणनाथ नमो नमस्ते। श्रीगिरिकंसवृद्यं भूतस्वं मङ्गलं मधुसूदनं मङ्गलं पुण्डरीकाख्यो मङ्गलं गरुडध्वजं मङ्गलं गरुडध्वज माधव माधव विष्णु माधव माधव हरि स्मरन्ति साधव नित्यं सकलकार्येषु माधव। ओम भूर्भस्वं गणपति नमः। वरुणायं वरुणस्तमर्वसि वरुणस्तरुतसदनसि वरुणस्तरुतसदनवासि वरुणायं नमः। वरुणाय आह्वयामि वरुणाय अत्रागच्छहं प्रतिद्यं गणपते नमः। गणपते आह्वयामि गणपते अत्रागच्छः। वरुणाय नमः। वरुणाय आह्वयामि वरुणाय अत्रागच्छद्य। आदित्यादि नभो नमः। आदित्या नभो आह्वयामि आदित्या नभो अत्रागच्छ। इन्द्रादि दशदिगपालवे नमः। इन्द्रादि दशकलय आह्वयामि इन्द्रादि दशकलय अत्रागच्छ। ग्रामदेवताय नमः। ग्रामदेवताय आह्वयामि ग्रामदेवताय अत्रागच्छ। यगच्छ यतिष्ठत्रादिष्ठानं गुरुमुद्यावान संस्थापन सन्ध्यान सकलचरण धनुतरस्तु मङ्गलपतये एषं गणपतये आसन पदासन पाद्यार्थ सदा नमः। वरुणाय आसन पदासन पाद्यार्थ सदा नमः। आदित्यादि नवरु आसन पदासन पाद्यार्थ सदा नमः। इन्द्रादि दशदिपालय आसन पदासन पाद्यार्थ सदा नमः। इदं ग्रामदेवताय नमः। ग्रामदेवताय आसन पदासन पाद्यार्थ सदा नमः। गणपति आदि द्वाविंशदेवताभ्यो शिरसे अर्घ्यं स्वाहा। गणपति आदि द्वाविंशदेवताभ्यो शिरसे अर्घ्यं स्वाहा। एतत् गणपति आदि द्वाविंशदेवताभ्यं शिरसे अर्घ्यं स्वाहा। नमः। बन्धद्वारं दुराधर्षं नित्यं कृष्णं करिष्मि। ईश्वरी सर्वभूतानां त्वामिहोपेष्यं श्रियश्च ते लक्ष्मीश्च पत्न्यां बहुरात्रि पार्श्वे नक्षत्राणि रूपं वसिनं व्यातमीशान सर्वलभमीशाणाय। ଧୂପ ଟିକେ ଗୋଟିଏ ବୁଲି ଦିଅ। ଧୂପ ସ୍ୱାହା ବନସ୍ପତି ରସ ଦିବ୍ୟ ଗନ୍ଧାର୍ୟ ସୁମନ ହରଣାଗ୍ରୟಂ ସର୍ବଦେବାନାଂ ଧୂପಂ ସ୍ୱାହା ପରିଆଚମନଂ। ଦୀପ ଉପରେ ରଖି ନମସ୍କାର କର। ଆୟୁର୍ଦେହି ଯଶ ଦେହି ଓಂ ଦୀପ ଦୀପାର୍ଥ ସୁପ୍ରକାଶ ମହାତେଜଂ ତିମିରାଂ ତିମିରାପ ଅଗ୍ନି ପ୍ରଜ୍ୱଳିତ ବନ୍ଦେ ଜାତ ବେଦ ହୁତାସନହମ୍। ନୈବେଦ୍ୟ ସଂସ୍କୃତ୍ୟ ବୀକ୍ଷଣଂ ପ୍ରକ୍ଷଣଂ ଶୈବ ଅବକୁଣ୍ଠେନ ସଦାଦନଂ ଅମୃତକରଂ ଶିବଂ। ଧର୍ମାୟ ନମଃ, ଜ୍ଞାନାୟ ନମଃ, ବୈରାଗ୍ୟାୟ ନମଃ, ଈଶାୟ ନମଃ, ବ୍ରହ୍ମଣେ ନମଃ, ମହାଲକ୍ଷ୍ମୀ ନମଃ, ଗଣାନାಂ ତ୍ୱାଂ ଗଣପତି ହବାମହି, ପ୍ରିୟାଣଂ ତ୍ୱାଂ ପ୍ରିୟପତି ହବାମହି, ନିଧିନାଂ ତ୍ୱାଂ ନିଧିପତି ହବାମହି। ବସ୍ୱମ ଗଣପତି ଦ୍ୱାବିଂଶ ଦେବତାଭ୍ୟं ନୈବେଦ୍ୟं ସ୍ୱାହା। ନୈବେଦ୍ୟାର୍ଥ ପରିହାସମନ୍ୟं ସଦା ନମଃ। ସବିତାରିତାରି ସିନ୍ଦୁର ଶୋଭାକର ବନ୍ଦେ ଶୈଳସୁତାସୁतं ଗଣପତି ସିଦ୍ଧିପ୍ରଦं କାମଦं। କଳସ ଉପରେ ପକେଇ ନମସ୍କାର କର। ଆୟୁର୍ଦେହି ଯଶୋ ଦେହି ଶ୍ରୀୟଂ ଦେହି ତୁମେ ବର୍ଷ ପୁତ୍ର ପୌତ୍ର ପ୍ରଭୁତଂ ଚ ଦେହି ମେ ଗଣନାୟକ। ବିଷ୍ଣୁର୍ଗଙ୍ଗାଦ୍ୟା ସରିତୃ ଅତ୍ରାଗଚ୍ଛତଃ। ଗଙ୍ଗେ ଚ ଯମୁନେ ଚୈବ ଗୋଦାବରୀ ସରସ୍ୱତୀ ନର୍ମଦେ ସିନ୍ଧୁ କାବେରୀ ଜଳେସ୍ମିନ୍ ସନ୍ନିଧି ଭବ। କୁରୁକ୍ଷେତ୍ର ଗୟା ଗଙ୍ଗା ପ୍ରଭାସ ପୁଷ୍କରାଣୀ ଚ ଏତାନି ପୁଣ୍ୟତୀର୍ଥାନି ଅସ୍ମତଃ। ଚନ୍ଦ୍ରାରିଷ୍ଟ ଖଣ୍ଡନ ନିମିତ୍ତାର୍ଥଂ ଅସ୍ମତ। କାୟିକ ବାଚିକ ମାନସିକ ସାଂସାରିକ ସର୍ବାରିଷ୍ଟ ଖଣ୍ଡନ ଗ୍ରହ ଖଣ୍ଡନ ନିମିତ୍ତାର୍ଥଂ ଅସ୍ମତଃ। ସଂକଳ୍ପ କରି ସେ ପାଣିରେ ତଳେ ଦିଅ। ହବନ କର୍ମ ସଂକଳ୍ପ ବିଷ୍ଣୁ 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 ଶୁକ୍ଲାମ୍ବରଂ ଧର ବିଷ୍ଣୁ ଶଶିବର୍ଣ୍ଣ ଚତୁର୍ଭୁଜ ପ୍ରସନ୍ନ ବଦନ ଧ୍ୟାୟି ସର୍ବ ବିଘ୍ନ ପ୍ରଶାନ୍ତ ସ୍ମୃତି ସକଳ କଲ୍ୟାଣଂ ଭାଜନଂ ତତ୍ର ଜାୟତି ପୁରୁଷୋ ତମଜମ ନିତ୍ୟଂ ବ୍ରଜାମି ଶରଣଂ ହରି। ଶଙ୍ଖ ଚକ୍ର ଗଦା ପାଣି ଦ୍ୱାରକା ନୀଳାଚ୍ୟୁତ ଗୋବିନ୍ଦ ପୁଣ୍ଡରୀକାକ୍ଷ। ଚନ୍ଦ୍ରାରିଷ୍ଟ ଖଣ୍ଡନ ନିମିତ୍ତାର୍ଥ ଚନ୍ଦ୍ରାରିଷ୍ଟ ଖଣ୍ଡନ ନିମିତ୍ତାର୍ଥଂ ଅସ୍ମତଃ। ଅଚ୍ୟୁତମସ୍ତୁ। ପାଣିରେ ତଳେ ଦିଅ। ଚନ୍ଦ୍ରାରିଷ୍ଟ ଖଣ୍ଡନାର୍ଥ ଚନ୍ଦ୍ରାରିଷ୍ଟ ଖଣ୍ଡନାର୍ଥଂ ଅସ୍ମତ। ସେ ଗୁଆକୁ ପୁଣି ଧର, ଗୁଆକୁ ପୁଣି ଧର। ଶଙ୍କର ବିଦ୍ୟାର୍ଥ ସିଦ୍ଧି ଅସ୍ତୁ। मार हुंकार मार, गदा की मार। जो मेरी बात ना माने, जो मेरा काज ना करे, तो दुहाई राजा रामचंद्र जी की, दुहाई माता जानकी की, दुहाई महादेव शिव शंकर की, दुहाई माता अंजनी की। लोहे की कोठरी, तांबे का ताला, मेरी रक्षा करे वीर बजरंग बाला। शब्द सांचा पिंड काचा, पूर्व मंत्र ईश्वर वाचा, सत्य नाम आदेश गुरु का। ଏଇନା ଟିକେ ହେଇଗଲାଣି। गुरु जी को आदेश, गुरु जी को प्रणाम। वीर हनुमान, राम के दूत, माता अंजनी के पूत, महाबली शूरवीर, भारतवर्ष का जवान, हाथ में लड्डू, मुख में पान, खेल खेल के लंका के चौगान। आओ आओ वीर हनुमान, पवन वेग से आओ, मेरे काज सवारो, सात समुद्र लांघ के आओ, का जारी भस्म कराओ, सिया सुलाए लक्ष्मण के प्राण।